सर्वात्मने नमः श्रीमन्त्रेण श्रियमावाह्य ॐ श्रीं श्रियै नमः आगच्छागच्छेत्यावाह्य फड सुदर्शन गायत्र्याभिमन्त्र्या रक्षासूत्रदेवतायै नमः प्रणामा स्वागता प्रतिमा स्थापना मुखीकरणमुद्रां प्रदर्श्य श्रामिति षडङ्गन्यासं कृत्वा ओम श्रामह्रयाय नमः श्री स्वाहा श्रोषुखाय वरस्यै गवदाय श्रो नेत्राभ्यां औषधे सहस्राय फट पद्मपत्रां प्रदर्श्य हवायुदेवतां नमः पादयोपाद्यं समर्पयामि आचमनीयं समर्पयामि औपचारिकेण स्नानं समर्पयामि स्नानानन्तरं भागधेयेनैवैनं प्रणयति ब्राह्मणार्षगोद्धरेत् ब्राह्मणोमेन देवताभिरुद्धरति यावदेव वै देवतास्ताः सर्वा वै ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्ना श्रीमन्ये देवता एव देवता प्रीणाति पर्याप्त्यानन्तरायाय सर्वस्तवादिरात्र उत्तममहद्भवति सर्वस्याप्यै सर्वस्य सर्वमेव वेदात् भवति सर्वं जगति पश्यति पौत्रं प्रजया योजेन एवं वेद श्रेष्ठानि द्रव्याणि चित्तिं दक्षस्य सुभगत्वमस्मि सुभगत्वमिति सुभगात्वम् अस्मेत्यस्मे वरिष्ठिम् अरिष्टिं तनूनाम् स्वात्मानम् सुधिरत्वम् सुधिरत्वमिति सुधिरात्वम् महते सौभागाय सत्यं तेषाभ्यां महिमानामिन्द्रियमिति इन्द्रियम् अस्मान्सु इंद्रावरुणा घृतश्चुतस्त्रिभिः घृताश्चुतः त्रिभिः स्वात्तेभिरवतं सुपत्पति पति इति पति एष विस्तवित् पवते मनीषी सोमः विश्वस्य भवानस्य राजेति राजा द्रप्साङ्गे ये रजन् विदधेष्विन्दोः इन्दुर्वि वारमव्यं समयाति अतियाति यातीति याति ओम स्वस्ति विनय ओम अनाधृष्टावरस्तादग्ने राधे बच्च आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजां मेदाः सुषदा पश्चाद्देवस्यास विदुराधे पत्ये चक्षुर्मेधा आश्रोतिरुत्तरतो धातुराधे पत्ये रागस्पोषं मेदाः विधृतिरुपरिष्टात् बृहस्पते राधे पत्योजो मेधा विश्वाभ्योमानाष्ट्राभ्यस्पाहे मनोरश्वासे कश्यपस्य त्रिगायुषं जपदग्ने स्त्रिगायुषं
यद्देवानान्त्रियायुषं तन्मे अस्तु त्रियायुषं येन धाता बृहस्पतिरिन्द्रस्य जायुषे भावतु तेन देववामि ब्रह्माणा जीवाता वे जीवानाय दीर्घायुत्वाय बलाय वर्चासे सुप्रजास्त्वाय जासा अथो जीव शरदः शतम् ओम भवजत भानाद संजोः अग्निस्त्रीडित्रिधातोऽन्याक्षेद विदथा कपिः सत्रे गौरेकादशागो जिहा यक्षच्च विप्रजच्छदा विप्रोधोतः परिष्कृतः न बन्धा बन्धके सभे इन्द्राभिष्टो दृगम्भताश्चम्बरस्थलवपुरो नवदिन्दष्टधिष्ठल् शतं वर्षिणः सहस्रं जजाकगो अथो प्रत्युदरश्च वीरान् उत भाताभिः च मन्नभेरदभेत्वा जहति पुत्रदेवाः अथा ब्रवीत् पुत्रमिन्द्रो हरिश्चल् सखे विष्णो वितरं विक्रमस्व रोचनो रोचभानः शोभनः शोभमानः कल्याणः प्रतिभागन्नादे दिमः प्राते भागान्नादा हिं धीमः ओ वा श्रिये आयुर्विश्वं विश्वमायुर्षे महि प्राजान्दाशाराधीनिधे यस्मै शातञ्जीवे मदातो वयन्ते चक्रदत्स्वपाय भूवदग्ने व्याजस्वरो दासे उरुचे युञ्जन्तु त्वा भरत विश्ववेदसामन्नाय रवासारातहौयम् दूरे चित्सन्तामरुषा स इन्द्रमाच्या वयन्तु सख्याय विप्रम् यद्गायत्रीम् बृहते मर्कमस्मै सौत्रामन्यादधूषन्त देवाः अद्भुत्वा राजा वरुणोऽह्वयद सोमस्त्वाह्वयद पर्वतेभ्यः इन्द्रस्त्वाह्वयद विद्याभ्यः शेनो भूत्वा विशापातेमाः शेनो हव्यन्नायत्वा परस्मादन्यक्षेत्रे अपारद्धम् चरन्तम् अश्विना पन्था गृणताम् सुगन्धा इमम् सा जाताभिसंवेशध्वम् ह्वयन्तु त्वा प्रतिजनाः प्रतिमित्रा वृषता इन्द्राग्ने विश्वे देवास्ते विशिक्षे मामधिधरन् यस्ते हवम् विवदत्स जातो यश्च निष्ट्याः अपाञ्चमिन्द्रतम् कृत्वा क्षेममिह वागमया ஆனலையானென்ன அகதே கொண்டு வந்து வந்து தானே இன்னருள் செய்து என்னை முத்தவம் தானானான் மீனாய் ஆமையுமாய் நரசிங்கமாய் குரலாய் தானார் ஏனமுமாய் கற்கியாம் இன்னம் கார்வண்ணனே ஓம் पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति आवहन्ते वितन्वाना वासागुं सिंहभगावश्च अन्नपाने च सर्वदा ततो मे श्रियवावः लोमशां बलभिः सह स्वाहा ब्रह्मचारिण स्वाहा शतमानं भवति सदाय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते तथास्तु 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 तथास्तु
తథాస్తు. శీఘ్రమేవ పునర్దర్శన సుమంగళి ప్రాప్తిరస్తు. శుభం. ఆశిషస్తందు సత్తాస్సందు యజమానస్య కామాః. రోచమాన శోభన శోభమాన కళ్యాణ. సహస్రవేద ప్రజ్వల ప్రజ్వల జ్వల జ్వల విశ్వరూప మహాపురుష సర్వభూతవశీకరణ శంకర సర్వరాగ ప్రవర్ధన సర్వోసారణ సర్వదేవ మహేశ్వర సర్వగ్రహ నివారణ సర్వయంత్ర ప్రభంజన సర్వదుఃఖ ప్రశమన సర్వద్వయ వినాశన సర్వబంధ విమోక్షణ సర్వదుస్వప్ననాశన సర్వభూతనమస్కృత సర్వభూతామేషణ జనార్దన నమోస్తుతే. రక్షాసూత్రాధిదేవతాభ్యో నమః. వేదే గంధాక్షర పుష్పధూపదీపోత్తరయాభరణాద్యలంకారాः సర్వోపచారాः. బృహస్పతిర్దేవాః పురవ్యచానో మహిషः శర్మయగోసదస్మిన్ హవే పురహూతః పురక్షే హర్యస్వమృణయోన్రపానారేరసోమాపరాదాः येन सपत्ना पदो भवन्विन्द्र निभ्रामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृश गोत्रम् वेत्तारमधिराजमक्रल्ल अर्वाञ्चमिन्द्रमुदो हवामहे गोजिह्वरविदस्वजित्यः इमन्नो यज्ञम् हवेरिरस्वास्य गुरुम् हरिवो मेदिलन्द्वा विश्वरूपाः पशवो वदन्ति. धेनुर्वाघस्मानुपसुष्ठुवैतु नारायणो कामयद प्रजा सृजेयेति. नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च. खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी. नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते. नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसे देवसमुत्पद्यन्ते. नारायणात् प्रवर्तन्ते नारायणे प्रणीयन्ते. एतद्ऋग्वेदशिरो योधीते. ॐ अध नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः. नारायण एवेदगो सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्मलो निराख्यातः शुद्धो देव एको नारायणः. न द्वितीयोऽस्ति कश्चित् एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति. एतद्यजुर्वेदशिरो यो भूते ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् लम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि. एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै स्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति.
ఇందదే ప్రజాపత్యం గోవింద గోవింద రాజసురాజయాతి ఓం విశ్వేత్తే సవనేషు ప్రభాధ్య జగర్భమఘవల్లింద్రసంభతే తారావతం యత్పురసంభృత తస్య వావృణాः సరభాయ